इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साधना शर्मा। प्रथमं मुख्यः वार्ताः। निर्वाचन आयोगेन बिहार विधानसभा निर्वाचनस्य तिथयः घोषिताः। प्रधानमन्त्रिणा पण्डित दीनदयाल उपाध्यायस्य जयन्त्यां भारतीय जनता पार्टी इति दलस्य कार्यकर्तृभिः सह संवादः विहितः। प्रशासनं वैद्युतानि वाहनानि संवर्धयितुं विद्युत् पीटिका चालितानि 70+600 बस वाहनानि 140+200 प्रभरण स्थात्राणि च स्वीकृतवत्। भारतीय चिकित्सा परिषद स्थाने राष्ट्रीय चिकित्सा आयोग अद्य अस्तित्वे वर्तते। अपि च सुविख्यातस्य पार्श्व गायकस्य एसपी बाला सुब्रह्मण्यस्य चेन्नय्यां जातं निधनम्। इदानीं वार्ताः विस्तरेण। बिहार प्रदेशे अक्टूबर मासस्य 28 दिनांकात् त्रिषु चरणेषु विधानसभा निर्वाचनं भविष्यति। निर्वाचन आयोगेन बिहार विधानसभा निर्वाचनस्य दिनांकः घोषितः। मतगणना नवंबर मासस्य 10 दिनांके भविता। मुख्यः निर्वाचनायुक्तः सुनील अरोड़ा अद्य नवदिल्ल्यां निर्वाचन कार्यक्रमं घोषयन् न्यगादीत् यत् आदर्श आचार संहिता सत्वरं एव प्रभावी भविष्यति बिहार प्रदेशे। प्रथमस्मिन् चरणे अक्टूबर मासस्य 28 दिनांके 170 आसनाय मतदानानि भविष्यन्ति। द्वितीयस्मिन् चरणे नवंबर मासस्य 94 आसनेभ्यः पुनः तृतीयस्मिन् चरणे नवंबर मासस्य 7 दिनांके 78 आसनेभ्यः मतदानानि भविष्यन्ति। श्री अरोड़ा अद्य न्यगदत् यत् सुरक्षा व्यवस्थायै उत्सवांच निधाय 43+200 सदस्यानां कृते राज्य विधानसभायाः निर्वाचनं अल्पेषु चरणेषु एव भवेत् इति निर्णीतम्। प्रधानमन्त्रिणा पण्डित दीनदयाल उपाध्याय महाभागस्य जयन्ती अवसरे भाजपा कार्यकर्तृभिः समं सम्भाषणं विहितम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना उदीरितं यत् संसदि पारिते विधेयके कृषि श्रम विधेयकयोः देशस्य कृषकाः अनावश्यक कर्मिभ्यः स्वातन्त्र्यं भविष्यति। तेन अद्य भारतीय जनता पार्टी इति कार्यकर्तारः दृश्य श्रव्य सम्भाषणेन सम्बोधिताः। श्री मोदिना विपक्षी दलानि विषयेऽस्मिन् कट्वा लोचितानि। तेन स्पष्टीकृतं यत् एतस्मात् प्रत्येकस्मिन् गतेषु कृषकेषु 85 लाभान्विताः भविष्यन्ति। प्रधानमन्त्री प्रोक्तवान् यत् कृषकाणां भद्र कल्याणाय तेषु बैंकीय लेखागारेषु लक्षात्मक कोटि रूप्यकात्मकः राशिः प्रेषितः। कृषक क्रेडिट कार्ड इति धनराशि पत्रस्य महत्वं प्रवदन् असौ कथितवान् यत् एतेन दुग्ध उद्योग मत्स्योद्योग सम्पृक्त जनाः अपि लाभान्विताः भविष्यन्ति। तेन उक्तं यत् कोविड महारोगस्य कालेपि दलीय कार्यकर्तारः संकटावरुद्धानां जनानां सहायतायै प्रयासरताः वर्तन्ते। प्रशासनेन वैद्युतिक वाहनानि संवर्धयितुं 600+ बसयानानि 200+ यांत्रिक स्थात्राणि च अभिसंस्कृतानि। प्रशासनेन यांत्रिक गतिशीलतां विवर्धयितुं
सप्तति उत्तर षट्शत वैद्युतिक बस यानानि एकचत्वारिंशत् उत्तर द्विशत यांत्रिक स्थात्राणि अभि स्वीकृतानि. Faster adoption and manufacturing of hybrid and electric vehicles in India. FAME इत्यस्याः योजनायाः द्वितीये चरणे महाराष्ट्र गोवा गुजरात चंडीगढ़ राज्येभ्यः बसयानानि अपि च मध्यप्रदेश तमिलनाडु केरल गुजरात पोर्ट ब्लेयर एतेभ्यः कृते यांत्रिक स्थात्राणि स्वीकृतानि. एकस्मिन् ट्वीट संदेशे श्री प्रकाश जावडेकरेण प्रोक्तं यत् निर्णयोऽयं सार्वजनिकं यातायातं पर्यावरण अनुकूलतां प्रदर्शयितुम् अस्ति. एतस्याः योजनायाः द्वितीय चरणं गतवर्षे प्रभावी भूतम्. एतस्याः कृते 10,000 कोटि रूप्यकात्मकः राशिः अनुमानितः. फेम इति योजना भारतदेशे वैद्युतिक वाहनानि विवर्धयितुं समारब्धा आसीत्. भारतीय चिकित्सा परिषदः स्थाने राष्ट्रिय चिकित्सा आयोगः अद्य प्रभृति अस्तित्वे समायाति. देशे चिकित्सा शिक्षा व्यवसायस्य च शीर्ष नियामक रूपेण राष्ट्रिय चिकित्सा आयोगः साम्प्रतम् अस्तित्वे समायातः. इदं भारतीय चिकित्सा परिषदः नाम परिवर्तनं जातम्. राष्ट्रिय चिकित्सा आयोग विनिर्माणात् सितंबर 18-2000 वर्षे 26 दिनांके निर्मित भारतीय चिकित्सा परिषदः भंजितः जातः. अपि च 64 वर्षीय भारतीय चिकित्सा परिषद अधिनियमोपि समाप्तं जातम्. दिल्ल्याः अखिल भारतीय आयुर्विज्ञान संस्थानस्य ईएनटी विभागस्य पूर्व प्रमुखः डॉक्टर सुरेश चंद्र शर्मा त्रिवर्षात्मकं यावत् आयोगस्य अस्य अध्यक्षः नियुक्तः जातः. चिकित्सा शिक्षा क्षेत्रे परिष्कार भूतं प्रावधानं इदं राष्ट्रिय चिकित्सा आयोगाधिनियमं राष्ट्रपतिना विगत वर्षे अगस्त 8 स्वीकृतिः प्रदत्ता. आयोगेस्मिन् एकमध्यक्षं समेत्य 10 पदेन 22 अंशकालिकः सदस्यः समाविष्टः सन्ति. सुविख्यातः पार्श्वगायकः एसपी बालसुब्रह्मण्यम् अद्य दिवंगतः. ते 74 वर्षीयाः आसन्. तेषां पुत्रेण एसपी चरणेन पुष्टिः कृता. श्री बालसुब्रह्मण्यम् अस्य मासस्य 5 दिनांके कोविड 19 संक्रान्तः आसन्. षोडश भाषासु 44 गीतानि प्रस्तुतानि. अन्ते पुनरेकवारं मुख्यः वार्ताः. निर्वाचन आयोगेन बिहार विधानसभा निर्वाचनस्य तिथयः घोषिताः. प्रधानमन्त्रिणा पण्डित दीनदयाल उपाध्यायस्य जयन्त्यां भारतीय जनता पार्टी इति दलस्य कार्यकर्तृभिः सह संवादः विहितः. प्रशासनं वैद्युतानि वाहनानि संवर्धयितुं विद्युत पीडिका चालितानि 70-600 बसवाहनानि 140-200 प्रभरण स्थात्राणि च स्वीकृतवत्. भारतीय चिकित्सा परिषदः स्थाने राष्ट्रिय चिकित्सा आयोगः अद्य अस्तित्वे वर्तते. अपि च सुविख्यातस्य पार्श्वगायकस्य एसपी बालसुब्रह्मण्यस्य चेन्नय्यां जातं निधनम् इति वार्ताः.